श्री सुब्रह्मण्य स्वामीय जयस्कन्दस्तोत्रम् ओ जय देवेन्द्रजा काता जय मृत्युञ्जयात्मजा जय शैलेन्द्रयणाता जय षण्भिता जय वेदादर जय षुख दे देश जय इति भोजस्त्रोत्र संपूर्ण ी षण्मुख स्तोत्रम केलोण नारदादिदेवयोगिबृन्दवृन्निकेतनं श्रीकरेष्ठनन्दनं भक्तलोकरोगदुःखपाभञ्जनं भावयामि सिन्धुतीरवासिनं षडाननं चम्पाकाटमालाति चोमादिमाल्यभूषितं दिव्यशक्किरीटहारकुण्डलाद्य अलङ्कृतम् कुङ्कुमदियुक्तदिव्यगन्धापङ्कलेपितम् भावयामिसिन्धुतीरवसिनं छडाननु आश्रिताखिलस्थलोकरक्षणामा

जंब वैरिकामिनी मनुरत्थावि मूरकम्, कुम्ब संब वायसर्वदर्मसारदायकम्, तंभवाप्धि पोतामिके यामाशु सिद्धिधं, भावयामि सिदूतीरवासिनंशडाननं, पूर्ण चंद्रबिम्ब

सर्वशत्रु संगवंग तक्षि मिन्द्र भावयामि सिंदूतीर वासिनम् इति इदीश्री मचंकर भगवता कुतो तिरुचेंदूर् श्री शन्मुगा स्तोत्रम संपत्रम।